शिवशक्त्या युक्तो यदि भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलः स्पन्दितुमपि अतस्त्वामाराध्यां हरिहरविरिञ्चादिभिरपि प्रणन्तुं स्तोतुं वा कथमकृतपुण्यः प्रभवति तनीयां सम्पांसुं तव चरणपङ्केरुहभवं विरिञ्चिः सञ्चिन्वन् विरचयति लोकान् विकलं वहत्येनं शौरिः कथमपि सहस्रेण शिरसां हरः भजति बसितो धूलनवधिम् आनामन्तस्तिमिरमिहिरद्वीपनगरी जडानां चैतन्य सबकमकरन्दस्रुतिजरी दरिद्राणां चिन्तामणि गुणनिका जन्म जलदौ निमग्नानां दंष्ट्रा मुररिपुवराहस्य भवति